श्रीरङ्गनाथपादुकासहस्रं पद्धति 24 द्वन्द्वपद्धतिः अनुष्टुप् प्रपद्ये पादुकारूपं प्रणवस्य कलाद्वयं पोदमिदमिदं यस्मिन्ननन्दस्यापि तत्पदम् वसन्तमालिका मणिपादुकयोर्युगं मुरारेर्मयि नित्यं विदधातु मङ्गलानि अधिकृत्य चराचरस्य रक्षामनुकम्पाक्षमयोरिवावतारः चरणौ मणिपादुके मुरारेः प्रणदान् पालयितुं प्रपद्यमानं प्रपदामिह दैवमानुषीणां प्रतिकारं युवयोर्द्वयं प्रदीमः मुरभिन्मणिपादुके भवत्योर्विहितो नूनमसौ मिथो विभागः भजताम परस्परप्रियाणामविरोधाय सुरासुरेश्वराणाम् अहितोन्मथनाय संश्रितानामलमालोकवशेन शब्दतो वा करयोश्चरथाङ्गपाञ्जन्यौ मधुहन्धुः पदयोश्च पादुके अवधीरितसाधुपद्धतीनामलसानां मधुवैरिपादुके द्वे इतरेतरसाहचर्यमिद्धं प्रतिपन्ने इव दैवपौरुषेणः रथोत्थता पार्श्वयोः सरसिजावसुन्धरे पादयोश्च मणिपादुके युवां सन्निकर्षतन चेन्मधुद्विषः किं करिष्यति कृदागसां गणः पादुके भवभयप्रदीपयोर्भावयामि युवयोः समागमं सक्तयोर्धनुज वैरिणः पदे विद्ययोरिव परावरात्मनोः रङ्गसीमनिरथाङ्गलक्ष्मणश्चिन्तयामि तपनीयपादुके शापदोषशमनाय तत्पदे चक्रवाकमिथुनं कृतास्पदं मानयामि जगतस्तमोपहे माधवस्य मणिपादुके युवां दक्षिणोत्तरगतिक्रमोचिते पद्धती इव मयूखमालिनः रङ्गनाथपदयोरलङ्क्रिया राजते कनकपादुकाद्वयी तद्विभूतियुगलीव तादृशी चन्ततः समविभागमाश्रिता वसन्ततिलकं साक्षात्पदं मधुभिदः प्रतिपादयन्त्यौ मानोपपत्तिनियते मणिपादुके द्वे अन्योन्यसङ्गतिवशादुपपन्नचर्याम् आज्ञां श्रुतिस्मृतिमयीमवधारयामि विश्वोपकारमधिकृत्य विहारकालेष्वन्योन्यतः प्रथममेव परिस्फुरन्त्योः दृष्टान्तयन्ति युवयोर्मणिपादरक्षे दिव्यं तदेव मिथुनं दिविषन्निषेव्यम् द्वावेव यत्र चरणौ परमस्य पुंसस्तत्र द्विधा स्थितवती मणिपादुके त्वं यत्रैव दर्शयति देवि सहस्रपात्वं तत्रापि नूनमसि दर्शिततावदात्मा पर्यायदो गतिवशान्मणिपादरक्षे पूर्वापरत्वनियमं व्यतिवर्तयन्त्यौ मन्ये युवां महदि विष्णुपदे स्फुरन्त्यौ
सन्ध्ये समस्तजगदामभिवन्दनीये अश्रान्तसञ्चरणयोर्निजसंप्रयोगादम्लानतां चरणपङ्कजयोर्दिशन्त्यौ मान्ये युवां रघुपतेर्मणिपादरक्षे विद्ये बलामदिबलाञ्च विचिन्तयामि। मन्दाक्रान्त अन्तर्मोहादविदितवदामात्मतत्त्वं यदावत्पद्यामित्तं परिचितवदां पादुके पापलोक्यां नित्यं भक्तेरनुगुणतया नादपादं भजन्त्यौ निष्ठे साक्षात् स्वयमिह युवां ज्ञानकर्मात्मिकेनः न्यस्तं विष्णोः पदमिह महत्स्वेन भूम्ना वहन्त्योराम्नायाख्यामविहदगतिं वर्तयन्त्योर्निजाज्ञाम् आसन्नानां प्रणयपदवीमात्मना पूरयन्त्योः द्वैराज्यश्रीर्भवति जगदामैकराज्ये भवत्योः अप्राप्तानामुपजनयतः सम्पदां प्राप्तिमेवं सम्प्राप्तानां स्वयमिह पुनः पालनार्थं यतेथे साक्षाद्रङ्गक्षितिपदिपदं पादुके साधयन्त्यौ योगक्षेमौ सुचरितवशान्मूर्तिमन्तौ युवाम्नः गीति बद्धहरिपादयुगलं युगलं तपनीयपादुके युवयोः मोचयति संश्रितानां पुण्यापुण्यमयशृङ्खला युगलम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे द्वन्द्वपद्धतिश्चतुर्विशी। ॐ